धर्मवासाय नमः ॐ धर्मिणे नमः ॐ धनञ्जयाय नमः ॐ मृत्युञ्जयाय नमः ॐ शुभञ्जयाय नमः ॐ निर्गुणाय नमः ॐ गुणात्मने नमः ॐ मुञ्जाय नमः ॐ गुणाकेशाय नमः ॐ ऊर्ध्वकेशाय नमः ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् एतेषां स्वधपुष्पाचलकर्तॄणां धर्मपत्नी समेतानां दहब्रह्माणां पुत्रकानां गोत्रकानां सप्तात्रकानां बान्धवर्गाणां दक्षैवस्यैरधीर्यं सुरभन्ननुताङ्गजे शरदिन्दसिताङ्गाय श्रीन्द्रसिंहाय मङ्गलम् प्रथितश्वेतवाराहकल्पाधीशपूर्वैराचार्यैः सत्कृतादास्तु मङ्गलम् गोविन्द।